स्कन्दोपनिषत्। यत्र संभिन्नतां याति स्वातिरिक्तविदाततिः संभिन्मात्रं परं ब्रह्म तत्स्वमात्रं विजृम्भते। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानगण एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्व्याप्त्यन्तः करणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाहमजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं प्रपञ्च विनश्यति। चिच्चडानां तु यो द्रष्टा सोच्युतां ज्ञानविग्रहः स एव हि महादेवः स एव हि महाहरिः स एव हि ज्योतिषां ज्योतिः स एव परमेश्वरः स एव हि परं ब्रह्म तद्ब्रह्माहं न संशयः। जीवः शिवः शिवो जीवः स जीवः केवलः शिवः तृषेण बद्धो व्रीहिः स्यातुषा भावेन तुण्डलः एवं बद्धस्तथा जीवः कर्मनाशे सदाशिवः पाशबद्धस्तथा जीवः पाशमुक्तः सदाशिवः। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुश्च हृदयं शिवः। यथा शिवमयो विष्णुरेवं विष्णुमयः शिवं यथान्तरं न पश्यामि तथा ते स्वस्तिरायुषी। यथान्तरं न भेदाः स्युः शिवकेशवयोस्तथा देहो देवालयः प्रोक्तः स जीवः केवलः शिवः। तजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् अभेददर्शनं ज्ञानं ध्यानं निर्विषयं मनः स्नानं मनोमलत्यागः शोचमिन्द्रियनिग्रहः ब्रह्मामृतं पिबेद्वैर्भक्ष्यमाचरेद्विरहरक्षणे वसेदेकान्तिको भूत्वा चैकान्ते द्वैतवर्जिते इत्येवमाचारे द्विमांस एवं मुक्तिमाप्नुयात्। श्रीपरमधाम्ने स्वस्ति चिरायुष्योन्नम इति विरिञ्च नारायण शङ्करात्मकं नृसिंहं देवेश तव प्रसादतः अचिन्तमव्यमक्तनमन्तमव्यं वेदात्मकं ब्रह्मनिजमं विजानते। त्वद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं तद्विप्रासो विपन्यवो जागृवांसः समिन्दते विष्णोर्यत्परं पदम् इत्येतन्निर्वाणानुशासनमिति वेदानुशासनमिति उपनिषत्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः इति स्कन्दोपनिषत् समाप्ता।